सुप्रभातं नमो नमः। अहम् इदानीं बेङ्गलूरुनगरे महाबोधि सोसैटी भगवान् बुद्ध यूनिवर्सिटी स्थाने अहं वसामि। अहम् एकं रमणीय कारणम् अहम् अपश्यन्, भवान् अपि पश्यतु। अत्र एकं नालिकेरवृक्षम् अस्ति। दर्शनीय आवासगृहं स्थानं नायक यतीन्द्रः उक्तवान्, एकमपि नालिकेरवृक्षं न छेदनं कृतवान् इति। एकमपि नालिकेरवृक्षं छेदनं कृत्वा दर्शनीय आवासं कृतवान् इति। भवान् अपि कदापि बहु निर्माणं करोतु, वृक्षं मा छिन्दतु इति अहं निवेदनं करोमि। पुनर्मिलामः। बहु धन्यवादः।